ये जो आर्य मृदाम यथा विनिमयो यत्र त्रिसर्गो कृषा मृषा धाम्ना स्वेन सदा निरस्तकुहकं परं धीमहि धर्मः प्रोज्झितकैतवोत्र परमो निर्मत्सराणां सतां वेद्यं वस्तुमत्र वस्तुशिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भूय भावुकाः स्वस्त्यस्तु समस्तजगतां अशेषसम्मङ्गलानि भवन्तु। सम्यक् श्लोकैकश्रवणपठनमात्रेण कलिकृत अखिलमल अपनोदनपटुतरे श्रीमद्भागवते महा श्रीमद्भागवते अद्य कथानुवादः तत्पूर्वं किञ्चित् पूर्वकथानुवादः हरये नमः श्रीकृष्णाय नमः। जुगुप्सितं धर्मकृतेऽनुशासनं स्वभावरक्तस्य महन्व्यतिक्रमः यद्वाक्यतो धर्म इतीतरः स्थितो न मन्यते तस्य निवारणं जनः। नारदः वेदव्यासं प्रति एवं प्रार्थनां विधास्यति, प्रार्थयति नारदः वेदव्यासस्य समीपे। अन्यैः किमुच्यते? वेदव्यासः कश्चन ऋषिः, तं ऋषिं प्रति नारदः आज्ञापयति इति लिखन्ति, तथा नास्ति। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। वेदव्यासो नाम कः? वेदव्यासः साक्षात् विष्णुः, अतः अयं नारदः विष्णोः भक्तः, अतः विष्णुं प्रति कथं वा आज्ञां विधास्यति सः, आज्ञां कथं वा करोति, न करोति किन्तु प्रार्थनां करोति, तदेव अस्माभिः पुनः उच्यते। अतः किं कृतवान् सः? वेदव्यासं प्रति वदति, जुगुप्सितं धर्मकृते अनुशासनं स्वभावरक्तस्य महान् व्यतिक्रमः। ये जनाः लोके वर्तन्ते, ते जनाः सर्वे जनाः विषयेषु समासक्ताः, पूर्णरूपेण विषयेषु समासक्तास्सन्ति, काम्यकर्मनिरतास्सन्ति, अज्ञाः सन्ति, तेषां पुनः यदि काम्यकर्मणः उपदेशः क्रियते तर्हि महान् अन्यायः भवति। कुतः? भवादृशाः ब्रह्मसूत्ररचयितारः, महाभारतग्रन्थस्य रचयितारः, महाज्ञानिनः, विष्णोरवतारभूताः, यदि काम्यं कर्म समीचीनं तदेव आचर्यत इति यदि उपदेशः क्रियते तर्हि किं कुर्वन्ति? काम्यकर्ममेव, काम्यकर्म यद्वर्तते तदेव आचरन्ति। अतः भवद्भिः किं वक्तव्यं? यत्किमपि भवद्भिः उच्यते चेत् सर्वं शृण्वन्ति इदानीं जनाः, हे वेदव्यासमहोदयेन उक्तम्, वेदव्यासः साक्षात् भगवान् विष्णुः, अतः सः यद्यद्वदति तत् सत्यं, तदेव वयम् अनुष्ठानं कुर्मः इति दृष्ट्या सर्वे भवतः भवद्वाक्यम् अनुसरन्ति। भवत्सु निष्ठा वर्तते, श्रद्धा वर्तते, भवत्सु अतिगौरवं वर्तते, अतः
भवद्भिः एतद् न वक्तव्यम्। अतः भक्तिमार्गम् उपदिश्य दुर्मार्गे यथा न पतन्ति ते तथा भवद्भिः करणीयम् इति नारदः वेदव्यासं प्रति उवाच। अनन्तरं विचक्षणो अस्य अर्हति वेदितुं विभो अनन्तपारस्य निवृत्तितः सुखं प्रवर्तमानस्य गुणैः अनात्मनः ततो भवान् दर्शय चेष्टितं विभोः। पुनः नारदः एवं वदति, केचन अग्नजनास्सन्ति, तेषां मनोबलं नास्ति, तेषां विषयेषु अत्यन्तम् आसक्ताः ते। ते किं कुर्वन्ति? अन्यशास्त्रं प्रति गच्छन्ति। कुतः? अन्यशास्त्रेषु कथम् अर्थान् सम्पादयितुं शक्यते इत्यादि विचाराः निरूप्यन्ते। अतः अन्यशास्त्रं प्रति गच्छन्ति अग्नजनाः, विषयासक्ताः, मनोबलरहिताः, ते गच्छन्ति। परन्तु विचक्षणः केचन बुद्धिमन्तः सन्ति, केचन बुद्धिमन्तस्सन्ति। ज्ञातं वा पद्मावती? बुद्धिमन्तः किं? बुद्धिमन्ताः वा? अर्जुन सका बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः बुद्धिमन्तः ओके बहुजनैव बुद्धिमान् बुद्धिमन्तः इति वदति। अतः केचन बुद्धिमन्तः जनाः सन्ति, ते किं कुर्वन्ति? भवद्भिः यद्यदुच्यते तदेव स्वीकुर्वन्ति। निष्कामकर्मणा भगवदनुग्रहः भवति, भगवदनुग्रहेण मोक्षः भवति इति मोक्षसम्पादनस्य यश्च उपायः वर्तते स तु उपायः भवद्भिः कथनीयः। बुद्धिमन्तः जनाः तत् स्वीकुर्वन्ति, अतः तादृशजनानां सज्जनानां सात्विकजनानां कृते भवद्भिः भागवतं वक्तव्यं, भागवतग्रन्थः रचनीयः इति नारदः वेदव्यासम् उद्दिश्य प्रार्थयामास। त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन् अपक्वोत पतिपतो यदि यत्र क्व वा भद्रम् अभूदमुष्य को वा अर्थ आप्तो भजतां स्वधर्मम्। अतः अत्र एवमुच्यते, त्यक्त्वा स्वधर्मं चरणाम्बुजं हरेः भजन् अपक्वोत पतेत्ततो यदि यत्र क्व वा भद्रम् अभूत् अमुष्य को वा अर्थ आप्तः भजतां स्वधर्मम्। मानवानां कृते नित्यं कर्म इति वर्तते, नैमित्तिकं कर्म इति वर्तते। इदानीम् अस्माकं ब्राह्मणानां कृते नित्यं कर्म किं? प्रातःस्नानादिकरणं, गोपीचन्दनधारणम्, अनन्तरं सूर्याय अर्घ्यप्रदानं, गायत्रीमन्त्रस्य अनुष्ठानं, भगवत्पूजा, तीर्थस्य स्वीकरणं, भगवत्तीर्थस्य त्रिवारं भगवत्तीर्थस्य स्वीकरणं,
अनन्तरं भगवते यन्निवेदितं वर्तते नैवेद्यम् इति यदुच्यते यन्निवेदितं अन्नं पुनः स्वीकरणम् इत्यादि नित्यं कर्म इति वर्तते। ज्ञातं वा? कर्णाटकभाषायाम् एकस्मिन् पद्ये वाजराजगुरुभिः एवमुक्तम्। किमुक्तं? कर्णाटकभाषां भवन्तः न जानन्ति। द्वारावतीय गोपी चंदनदिन्द श्री विष्णुवीन वरनामवनेन्दु एरडारूर्ध्वपुंड्रगळ धरिसेंदेंदु वीरवैष्णव गुरुवा वीरवैष्णव गुरुवा सेरी संतप्त सुदर्शन शंखव धारणेयनु भुज युग दोळु माडुता मुरारिय मंत्रगळ वरिंद केळुत ओरंते जपिसुतिरु नी ओरंते जपिसुतिरु मनवे नारायणननने नारायण नामन्निसु अर्चिसु आराधने गळ्ळमाडुत पाडुत नीराजनदिंदल अर्चिसु मेचिसु पारायण प्रियना वेदपारायण प्रियना हरिनिर्माल्यव शिरदि धरिसुतलिरु यद्यत् कर्तव्यं प्रतिदिनं इति उच्यते। हरि निर्माल्यव शिरदि धरिसुतलिरु हरिणे वेद्यवने भुञ्जिसुतिरु इरुळु हगलु हरिस्मरणय बिडदिरु दुरुळर कूडदिरु दुरुळर कूडदिरु हरिपद तीर्थद नेमव बिडदिरु हरिपर देवते यंदरु हुतलिरु गुरुमुखदिंद सच्छास्त्र पुराणव निरुतदि केळुतली नी निरुतदि केळु मनवे नारायणननने मधुरयागिर उल्गुवाक्यय बुद्धमनोज्ञय पुष्करेक्षण विधिकरीरिमा वीरमुह्यती अधरसीधुना आप्याययस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमंगलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जनाः जयति तेदिकं जन्मना व्रजः श्रयत इन्दिरा शश्वदत्र हि दयितदृश्यतां त्वां दिदृक्षतां त्वयि गता सवः त्वां विचिन्वते त्यक्त्वा सधर्मं चरणं भुजं हरेर्भजन् नपक्वोत पदे यतो यदि एतदुच्यते। हा पद्मावती एतद्वद् इत्यादिकम् एतत् सर्वं मया कुतः उक्तम्? रेणुदासः वदतु अर्जुनसखा दामोदर पंडित वदतु why I told these things najanami acharya kripaya vadatu this is the level when we can speak about
Chaktva Swadharmam. So the gopi. No, I started to tell about Nitya Karma. Okay? I started about what to do every day, a person. That is called Gopi Gita. Yes. Ataha Nityam Karma Kim Ityasmin Vichare Prataha Uttanam Bhagavad Dhyana Karanam Sri Krishna Mantrasya Japa Karanam Ityadikam Nityam Karma Bhavati Anantaram Naimittikam Karma Iti Kinchit Vartate Idanim Kim Bhavati Iti Uchyate Bhagavataha Aradhanam Asmabhihi Karaniyam Bhagavat Puja Karaniya Bhagavad Dhyanam Karaniyam Tadanim Kimbhavati Nityam Yat Karma Vartate Atva Naimittikam Karma Yad Vartate Tat Kritva Anantaram Bhagavat Smaranam Kartum Kadachit Avakashaha Naupalabhyate Tadanim Kim Karanam Karaniyam Iti Vatra Vachyate Iti Bhagavadaradhanam Kartum Pravrittaha Sajjanaha Bhagavat Smaranam Kartum Pravrittaha Sajjanaha Iti Kalavakashaha Tasya Nabhavati Tarhi Nityam Karma Iti Yadvartate Tasmin Karmani Sankochah Karaniyaha Kinchidiva Acharya Kinchidiva Charitva Anantaram Bhagavat Smaranadikam Aradhanadikam Karaniyam Bhavati. Evancha Bhagavad Aradhanam Tyaktva. Yadi Kadachid Maranam Bhavati. Bhavatu Nama Maranamapi Chintanasti. Kutaha Anyasmin Janmani Agamini Janmani Tad Bhagavad Aradhanam Yat Purvam Vihitam Vartate Tasya Punaha Tasya Punaha Punapunaha Tatra Uttaratra Kartum Shakyate. If a person died in the middle of Bhagavad Puja or Bhagavad Aradhana, then also he can continue his Bhagavad Aradhana in the next Janma. It is accepted. Okay. Ataha Bhagavad Aradhanam Tatra Bhagavad Aradhana Vishaye Sankochahana Karaniyaha Vihita Karma Charanam Iti Yadvartate Tasya yadi vignaha bhavati tarhi asmakam kleshaha na bhavati papam na bhavati parantu bhagavad aradhanam kadapi natyajyam iti uchyate. Sri Krishnasya pratidinam sevanam tasya smaranam nama sankirtanam bhajanadikam Nevedyasya samarpanam ityadikam kadapi natyajyam. We should not leave that one. One should do every day. Tasyaiva heto prayateta kovido nalabhyate yad brahmatam upariyadaha talabhyate dukkhavad anyatasukam kalena sarvatra gabhira ramasa. Yeta duchyate. Tasyaiva hetoho prayateta kovidaha nalabhyate yad brahmatam upariyadaha talabhyate dukkhavad anyatasukam kalena sarvatra gabhira ramasa. Iti vartate. Idi kamyam karma yadvartate tadeva prati janmani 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 cha asmabhi idi kamyam karma yadvartate tadeva yadi kriyate tarihi asmakam swargaha upalabhyate anantaram punaha bhulokam prati agachati punaha atra maranam prapya punaha punyam sampadya punaha swargalokam prati gachati Iti evam karmena tridiva nireya bhu gocharan nitya baddhan. Iti vichyate.
त्रिदिवं प्रति गच्छति भूलोकमागच्छति कदाचित् पापेन नरकं गच्छति इति त्रिदिव निरय भू गोचरान् नित्यबद्धान् सः लोकत्रयमेव गच्छन् भवति मोक्षसुखं न लभ्यते यदि काम्यकर्मणि अस्माकं मनः भवति चेत् भगवदाराधनेन पुनः अस्माकं मोक्षः एव उपलभ्यते अतः मोक्षप्राप्त्यर्थं भगवदाराधनं करणीयं श्रीकृष्णस्य मन्त्रजपः करणीयः अनन्तरं कृष्णनाम स्मरणं करणीयं भागवतादिग्रन्थानाम् अध्ययनं करणीयं भगवतः नैवेद्यं प्रतिदिनं समर्पणीयं यद्यद् उच्यते तत्पूर्वं कृष्ण एतत् सर्वं तवार्पितमस्तु इति उक्त्वा अनन्तरं खादनं करणीयम् इति उच्यते तावदेव अनन्तरं कीर्तनादिकं करणीयं भागवतग्रन्थस्य अध्ययनं कदापि न त्याज्यम् श्लोकार्धं श्लोकपादं वा इति वर्तते भगवद्गीतायाः अध्ययनं नैव त्यजनीयं नैव हातव्यं प्रतिदिनं भागवतस्य भगवद्गीतायाश्च अध्ययनम् अस्माभिः करणीयं किञ्चिदिव एकः श्लोकः अथवा एकः पादः तस्य पठनं करणीयम् इति उच्यते तदानीं मोक्षः उपलभ्यते अतः बुद्धिमान् पुरुषः तत्रैव प्रयत्नं विधास्यति विषयसुखार्थं विशेषप्रयत्नः अनावश्यकः इति अत्र उच्यते विषयस्य विषयेभ्यः यत् सुखं भवति अस्माकं तदर्थं विशेषप्रयत्नः नैव करणीयः यथा तदुच्यते प्रारब्धकर्मणः सकाशात् यथा दुःखम् अस्माकं भवति तद्वदेव विषयसुखमपि विषयेभ्यः सुखमपि प्रारब्धकर्मणः सकाशात् अस्माकम् आगच्छति अतः विषयपदार्थेभ्यः सुखं भवेत् इति दृष्ट्या विशेषप्रयत्नः नैव समाचरणीयः ज्ञातं वा पद्मावती यद् किमुक्तं यतः चिन्तयतु कदाचित् एवं भवति अस्माकं गृहे अद्य पाकः न कृतः ओके अद्य किं खादनीयम् इति विचारः भवति परन्तु येन केनापि दूरवाणीद्वारा भो मित्र कृपया अस्माकं गृहं प्रति आगच्छतु अस्माकं गृहे विशेषः वर्तते इति आह्वानं करोति सः तदानीम् अस्माभिः किं क्रियते तत्र गम्यते एवञ्च खादनार्थं बहु उपलभ्यते तत्र अतीव खाद्यते अस्माभिरपि तेन अत्यन्तं सुखं भवति एतदर्थम् अस्माभिः प्रयत्नः आचरितो वा अस्माकं पूर्वं ज्ञानम् आसीद्वा नैव आसीत् अकस्मादेव खादनसुखम् अकस्मादेव उपलब्धम् यथा दुःखम् उपलभ्यते तद्वदेव सुखमपि साक्षात् प्रारब्धकर्मणः वशात् अस्माकम् उपलभ्यते एव अतः विषयसुखार्थं विशेषप्रयत्नः अस्माभिः नैव समाचरणीयः इति उच्यते कदाचित् उपलभ्यते एव भगवान् तथा अनुगृह्णाति इति उच्यते श्रीकृष्णस्य अनुग्रहः भवति सः ददाति सर्वम् ओके इति उच्यते अतः मोक्षसुखं कुतः उपलभ्यते मोक्षः कथं प्राप्यते भगवदाराधनेन भगवन् नामस्मरणेन नामसङ्कीर्तनेन भागवतादिग्रन्थानां पठनेन भागवतस्य विशेषरूपेण श्रवणं करणीयं भागवतस्य यदि श्रवणं क्रियते तर्हि साक्षात् मोक्षः उपलभ्यते असारे संसारे विषयविषसङ्गाकुलधियः क्षणार्धं क्षेमार्थं
पिबत सुखगाथातुलसुधां एतदुक्तं पिबत सुखगाथातुलसुधां सुखेन यदुक्तं शुकाचार्येण यद्युक्तं भागवतकथा तां कथां शृणुत अतुलसुधां अतः अस्माकं मोक्षः उपलभ्यते। न वै जनो जातु कथञ्चनाव्रजेत् मुकुंद सेव्यन सेव्यन्य वदंग संस्मृतिम् स्मरन् मुकुंदांघ्रिपगूहनं पुनः विहातुमिच्छेन्न रसग्रही जनः। एतदुच्यते किमुच्यते अत्यन्तं स्वारस्यं वर्तते अत्र उच्यते यदि भगवदाराधनं क्रियते तर्हि अस्माकं संसारबन्धः न भवति। अन्यत् यत्किमपि कर्म यदि क्रियते पुनः अस्माकं मनसि वेदना जायते क्लेशः जायते चिन्ता अभिवर्धिता भवति। पद्मावती अनुवादं कृत्वा स्थापयतु रष्यन् भाषायां। यदा पश्यतु इदानीं मित्रस्य गृहं प्रति गच्छामः तत्र यः कोऽपि कार्यक्रमः भवेत् तेन साकं सम्भाषणं क्रियते अथवा अन्य कार्यक्रमं प्रति गच्छामः तत्र बहुभिः साकं सम्भाषणं क्रियते इदम् एकं कर्म। एतेन किं भवति अस्माकं पुनः मनसि क्लेशः एव भवति। अन्यान्यविषयाः अस्माकं मनः प्रविशन्ति तेन मनसि खेदः जायते सुखं न जायते दुःखम् अभिवर्धते एव। यत्र कुत्रापि गच्छतु भवान् गृहे एव स्थित्वा एकवारं विचारं करोतु। दामोदर पण्डित एकवारं विचारं करोतु गृहे स्थित्वा वयम् आलोचनं कुर्मः उक्रेन् इदानीं कथम् अस्ति पुटिन् किं करोति इत्यादि यदि विचारः क्रियते तर्हि मनसि खेदः जायते क्लेशः भवति दुःखं जायते। तद्विहाय यदि गृहे स्थित्वा श्रीकृष्णः बाल्ये किं किं कृतवान् प्रथमतः श्रीकृष्णेन किम् आचरितं बाल्यावस्थायां श्रीकृष्णः प्रथमं कं राक्षसं जघान द्वितीयं कं सः संजहार इति यदि वयम् आलोचनं कुर्मः ओ श्रीकृष्णः यदि बाल्यावस्थायाम् एव श्रीकृष्णः पूतना समागता तां पूतनां संजहार संहारं कृतवान् श्रीकृष्णः द्वितीयत्वेन पुनः अन्यः राक्षसः समागतः सः तृणावर्तः तमपि संहारं कृतवान् तृतीयः कः एवं क्रमेण यदि विचार श्रीकृष्णं स्वीकृत्य श्रीकृष्णस्य कथां स्मरामः अथवा गजेन्द्रमोक्षस्य स्मरणं भवतु वा समुद्रमथन विषयो वा अन्ये ये विषयास्सन्ति भागवतोक्ताः तेषां स्मरणेन मनसि क्लेशः दुःखं व्यथा वेदना न जायते। We never feel so. If we start to think about Sri Krishna or the stories of Sri Krishna or the stories of Bhagavata, if we are going thinking about the stories, then we never feel worry.
श्रीकृष्णस्य यदि विचारः मनसि क्रियते तर्हि कदापि दुःखं न भवति। अन्यः यः कोऽपि संसारस्थः विषयः भवतु तर्हि अस्माकं पुत्रस्य विचारं चिन्तयामः, अस्माकं पतिं स्वीकृत्य विचारं कुर्मः, पुनः मनसि क्लेशः भवति। तन्मास्तु एकत्र स्थित्वा अहं कथमस्मि, मया किं करणीयम् आसीत् इति अस्माकं विषये यदि चिन्तनं कुर्मः तर्हि अपि अस्माकं मनसि कोलाहलः भवति। एतत् कर्तव्यमासीत्, तत्र धनं सम्पादनीयमासीत्, तत् न सम्पादितम् इति अस्माकं मनसि क्लेदः भवति, क्लेशः भवति। यदि श्रीकृष्णम् उद्दिश्य स्मरणं क्रियते, भागवतकथां स्वीकृत्य यदि स्मरणं क्रियते तर्हि कदापि क्लेशः न भवति, मनसि प्रसन्नता भवति। तदेव उच्यते, तदेव अत्र उक्तं, यः मुकुन्दस्य समाराधकः वर्तते सः इतरकर्मिणाम् इव संसारबन्धने न बद्धो भवति। मुकुन्दस्य यत् पादकमलं वर्तते तस्य आलिङ्गनेन यत् सुखम् अस्माकम् उपलभ्यते तत् सुखम् अन्येन केनापि न उपलभ्यते। अतः यः मुकुन्दं प्रति समागच्छति, श्रीकृष्णं प्रति विचारं यः करोति, सः कदापि तत्र यत् सुखम् उपलब्धं तत् सुखं हातुं नैव प्रवृत्तिं करोति। हा तदेव सुखम् इति तत्रैव मनः प्रवर्तते, अन्यत्र मनः न प्रवर्तते इति एतत् स्मरन् मुकुन्दाङ्घ्रिपगूहनं पुनः विहातुमिच्छेन्न रसगृहीजनः। रसगृहीजनः विहातुं न इच्छेत् पुनः सः मुकुन्दपादारविन्दं स्वीकृत्य रसास्वादं कुर्वन् सः कदापि मुकुन्दस्मरणं न त्यजति, कुतः मनसि प्रसन्नता भवति इति दृष्टि। अतः तदेव करणीयम् इति उच्यते। हरे नमः इति इदानीं श्वः किम् अस्ति? हे अर्जुनसखा, लिखितं वा? लिखितं लिखितं वा? कदा इति लिखितं? 7 o'clock morning time. Moscow time 7 morning. Moscow time 7 वा? श्वः अस्माकं 9:30 अस्माकं 9:30 ओके, समीचीनं। गीताम् उद्दिश्य अहं वदामि, ए अनुक्षणं पद्मावती रष्यन् भाषायां लिखतु भवती। ओके, हरे नमः, श्रीकृष्णाय नमः, कृष्णाय प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरीरिमा वीरमुह्यतिः अधरसीधुना अप्याययस्वन तव कथामृतं सप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जनाः दयितदृश्यतां दिक्षुतावकाः त्वयि धृता सवः त्वां विचिन्वते शरदुदाशये साधुजातसत्
सरसी जोधर श्री मुषादृश सुरतनाथ ते शुल्कदासिका वरद निघ्नतो कृष्ण नेह किं वदः विषजलाप्रिया कृष्ण व्यालराक्षसात् वर्षमारुतात् कृष्ण वैद्युतानलात् वृषमयात्मजात् कृष्ण विश्वतो भयात् वृषभते भयं कृष्ण रक्षिता मुहुः नकल गोपिका कृष्ण नंदनो भवान् अखिल देहिना कृष्ण अंतरात्मदक विखन सार्चितो कृष्ण विश्वगुप्त ये सखौ देहिवान् कृष्ण सात्वताम कुले विरचिता भयं कृष्ण वृष्णिवर्यते चरणमीयुषां कृष्ण संस्मृते भयात् करसरोरुहं कृष्ण कांतकामदं शिरसि धीहिनः कृष्ण श्रीकरग्रहं व्रजजनार्त्यहं विरयोषितां निजजनस्मय ध्वंसनस्मित भज सखे भवे किंकरी स्मनो जलरुहाननं कृष्ण चारु दर्शय प्रणत देहिनां कृष्ण पापकर्मणां प्रणत देहिनां कृष्ण पापकर्षणं तृणचरानुगं कृष्ण श्रीनिकेतनं फणिपणार्पितं कृष्ण ते पदाम्बुजं कृणुकुचेशुनः कृष्ण कृंधि हृच्छयं मधुरयागिद वल्गुवाक्यय बुधमनोज्ञय पुष्करेक्षण विधिकरीरिमा वीरमुह्यती अधरसीधुना आप्याययस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमंगलं श्रीमदाततं भुवि गृणन्ति ते भूरिदा जना पद्मावती एकं श्लोकं वद अनन्तरं रहसितं प्रिय एकं ऐ नैव ऐ हरि ओम् पद्मावती वदति एकं श्लोकं रहसितं प्रिय प्रेमवीक्षणं विवरतं च ते ज्ञानमङ्गलम् रहसि संविदो या हृदि स्पृशा नेक्स्ट अर्जुन सका वदतु कृष्ण कृष्ण पदम शिलतृणाकुर कृष्ण कृष्ण कांत प्रजरेणु वो शीघ्रमेव वद दिन परीक्षये नीलकुंतलाय
घनरजस्वलं कृष्ण दर्शयन् मुहुः मनसि नस्मदं कृष्ण वीरयच्छसि दामोदरः वद प्रणतकामदं पद्मजार्चितं ए वद भोः पंडित केन उक्तं पंडित इति पंडित शब्द से अर्थ कः पद्मावती पंडा अस्य अस्ति इति पंडितः पंडा पंडा मीन्स भगवद् विषयक ज्ञानम समीचीनतया यस्मिन् वर्तते सः पंडितः भवति ज्ञातं वा डू यू अंडरस्टूड यस वद परतकामदं वद भोः पंडित महोदय प्रणतक नटालिया वदति अन्यथा भवान यदि न वदति तर्हि नटालिया वदति शी विल टेल इट्स माय फर्स्ट टाइम आई डोंट नो यस यस नो एवरीवन कैन से दिस वन because this is Gopi Gita and it is very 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 simple one. I yes. will learn it for the second time. Yes, vadato Natalia. Pranamatam Krishna. Pranamatam Adam Krishna. Padmajarchitam. Padmajarchitam. Haranimandanam. Haranimandanam. Krishna. Krishna. Heyamapadi. Heyamapadi. Charanapankajam. Charanapankajam. Krishna. Krishna. Shantamanchate. Shantamanchate. Ramananastaneshu. Ramananastaneshu. Krishna. Krishna. Arpayadihan. Arpayadihan. Tulasi bo. Tulasi. Hey, Naima. Tulasi atra vartate. तुलसीं प्रति वदामि सुरतवर्धनम् सुरतवर्धनम् कृष्ण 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 शोकनाशनम् शोकनाशनम् स्वरितवेणुना कृष्ण कृष्ण सुष्ठुचुम्बितम् कृष्णचुम्बितम् सुष्ठुचुम्बितम् सुष्ठुचुम्बितम् इतररागभी इतररागभी स्मरणं दृणां स्मरणं दृणां वितरवीरनः इतरवीरनः कृष्ण कृष्ण ते धरामृतं ते धरामृतं पद्मावती वदति शृणोतु अटति यद्भवान् कृष्ण अततियन् भवान् कृष्ण आनिकाननम् रुतियुं गायते कृष्णं त्वामपाश्यतम् कुटिलकुन्तलम् कृष्ण श्रीमुखं च ते जड उदीक्षतम् कृष्ण पक्ष्मकेन्द्रशम् पतिसुतान्वय कृष्ण भ्रातृबान्धवान्
अति विलंघ्यते अच्युता गति विदस्तवोद्गीत मोहिता कितवयोषिता सर्वे वदन्तु पंडिता भवान् अपि वदतु अर्जुन व्रजरेण वदतु रहसि संविदं कृष्ण मधुर श्री कृष्ण ಹರೇ ನಮಃ ಹರೇ ನಮಃ.